हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 12. दिनम्। अग्रिमश्लोकः 33तमः श्लोकः। येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च। पुनः अग्रिमं श्लोकमपि पठामः। आचार्याप्यतरः पुत्राः तथैव च पितामहाः मातुला श्वशुरा पौत्राः श्याला सम्बन्धिनस्तथा। एतत् श्लोकद्वयमपि युगपत् पठनीयं भवति। अत्र पदच्छेदः येषाम् अर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च ते इमे अवस्थिताः युद्धे प्राणान् त्यक्त्वा धनानि च। अत्र काङ्क्षितं नः अहम् अनुस्वारसन्धिमां त्यजामि। सर्वत्र यत्र यत्र मकारस्य अनुस्वारः भवति तद् अस्माभिः ज्ञायते इति कारणेन अहं त्यजामि। अत्र नः राज्यम् इत्यत्र विसर्गस्य उत्वं पुनः गुणादेशः। पुनः ते इमे इत्यत्र त इमे तत्र पुनः अयादेशे कृते यकारलोपः विकल्पेन भवति, अतः त इमे इति रूपम्। पुनः इमे अवस्थिताः इत्यत्रापि पुनः पूर्वरूपसन्धिः भवति। इदानीम् अन्वयं पश्यामश्चेत् वाक्यद्वयं वस्तुतः अस्ति। अत्र प्रथमे वाक्ये क्रियापदं तु अस्ति इति क्रियापदम्। अत्र किम् अस्ति चेत् काङ्क्षितम् अस्ति। अत्र काङ्क्षितं नाम अत्र राज्यम् इति तस्य विशेषणम्। अत्र राज्यं भोगाः सुखानि एतानि तत्र विशेषणानि भवन्ति। सो राज्यं काङ्क्षितम् अस्ति, भोगाः काङ्क्षिताः सन्ति, सुखानि च काङ्क्षितानि सन्ति इति तत्र पूर्णान्वयः भवति। नः काङ्क्षितम् अस्ति, अस्माकं काङ्क्षितम् अस्ति अथवा अस्माभिः काङ्क्षितम् अस्ति इत्येव तत्र अर्थः। अत्र येषाम् अर्थे for whose benefit or for whose purpose राज्यं भोगाः सुखानि च अस्माभिः काङ्क्षितम् अस्ति। अर्थः गम्यते मन्ये। स यस्य निमित्तं वयं राज्यम् इच्छामः, भोगान् इच्छामः, सुखानि च इच्छामः, ते इमे दे आर् अवस्थिताः सन्ति। ते अवस्थिताः सन्ति, ते सम्मिलिताः अत्र सन्ति, युद्धे सन्ति, युद्धे सम्मिलिताः सन्ति। किं कृत्वा? प्राणान् धनानि च त्यक्त्वा युद्धे अवस्थिताः सन्ति। So for whom we want to get Rajyam, Bhoga and Sukha, they are all here living their life and wealth. So इदानीम् अर्थः कः गम्यते? ते येषां निमित्तं वयं युद्धं कृत्वा राज्यं सम्पादयितुम् इच्छामः, भोगम् अनुभवितुम् इच्छामः, सुखम् अनुभवितुम् इच्छामः युद्धात् परम्, ते सर्वे अत्रैव प्राणं त्यक्त्वा धनं च त्यक्त्वा अत्र सन्ति। अतः यदि राज्यं वयं प्राप्नुमः, भोगं वयं प्राप्नुमः, सुखं प्राप्नुमः, तेन किं प्रयोजनम् इति अत्र भावः अवगम्यते। सरलः एव अर्थः अत्र। इदानीं ते इमे इत्यत्र ते के इति पृच्छामश्चेत् तदानीम् अग्रिमश्लोकः भवति। तत्र ते के इति उच्यते। अत्र आचार्याः, पितरः, पुत्राः तथा एव च पितामहाः, मातुलाः, श्वशुराः, पौत्राः, श्यालाः, सम्बन्धिनः तथा। एते सर्वे एतेषां कृते एव युद्धं क्रियते। अतः युद्धे यदि जयः भवति, एतैः सह राज्यं, भोगाः, सुखानि च अनुभूयन्ते। यदि एते एव अत्र प्राणं च सुखं च धनं च सर्वं त्यक्त्वा तत्र युद्धार्थं सिद्धाः सन्ति, तर्हि केषां निमित्तम् अस्माभिः युद्धं करणीयम् इति अर्जुनस्य वादः अत्र। अतः एतद् श्लोकद्वयमपि युगपत् पठनीयम्।
पूर्वस्मिन् कस्मिंश्चित् श्लोके अस्माभिः दृष्टम् आचार्याः के पितरः के सन्ति पुत्राः के तत्र उदाहरणानि अस्माभिः दृष्टानि प्रायशः तत्र द्रष्टुं वयं शक्नुमः यदि प्रश्नः भवति तत्र अत्र इतोपि एकः विषयः यत्र यत्र ताप्रत्ययः भवति ताप्रत्ययः यत्र यत्र भवति तत्र सर्वत्र एकवारं परिशीलनीयं क्वचित् ताप्रत्ययः वर्तमानकाले भवति क्वचित् भूतकाले भवति क्वचित् कर्तरि भवति क्वचित् कर्मणि भवति क्वचित् भावार्थे अपि भवति ताप्रत्ययः अतः एकवारं सर्वत्र एकवारम् अस्माभिः दर्शनीयम् पूर्वम् अस्माभिः दृष्टं परया कृपया आविष्टः इत्यत्र आविष्टः तत्र ताप्रत्ययः अस्ति स ताप्रत्ययः तत्र कर्मणि अर्थे भवति ताप्रत्ययः तथा अत्र जीवितेन इत्यत्र जीवित इत्यत्र अपि ताप्रत्ययः अस्ति अत्र जीवितम् इत्यस्य अर्थः जीवनम् इति अर्थः भवति अत्र ताप्रत्ययः भावार्थे भवति अत्र तु भूतार्थे नास्ति अत्र भूतकालार्थे अत्र ताप्रत्ययः नास्ति तथा कर्मणि अर्थे अपि नास्ति अत्र भावार्थे अत्र ताप्रत्ययः भवति जीवितेन नाम जीवनेन इत्येव तत्र अर्थः तथा अत्र अग्रिमश्लोके काङ्क्षितम् इत्यत्र वर्तमानकालार्थे अत्र काङ्क्षित इत्यत्र ताप्रत्ययः भवति अत्र राज्यं भोगाः सुखानि च इष्यमाणानि इत्यपि वर्तमानकालार्थे भवति तथा भूतकालार्थे भवति यथा कथं भूतकालार्थे भवति अस्माभिः राज्यं काङ्क्षितम् अतः वयम् अत्र सम्मिलिताः स्मः तस्मिन् अर्थे तत्र भूतकालार्थे ताप्रत्ययः तथा वयं राज्यम् अधुना अपि वयम् इच्छामः अतः वयम् अत्र सम्मिलिताः स्मः तस्मिन् अर्थे अपि तत्र वर्तमानकालार्थे अपि काङ्क्षितशब्दः तत्र भवति परन्तु अत्र भावार्थः नास्ति तथा यत्र यत्र ताप्रत्ययः भवति तत्र विशेषतया ज्ञातव्यम् Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.